हेयं शुभतममतिमेयं शुद्धसौख्याप्त्युपायं सकलनिगमगेयं सर्वशब्दाभिधेयं नवजलधरकायं नौमि लक्ष्मीसहायं विघ्नौघवारणं सत्याशेषविश्वस्य कारणं करुणासिन्धुमानन्दतीर्थबन्धुं हरिं भजे अभ्रमं भङ्गरहितम् अजडं विमलं सदा आनन्दतीर्थमतुलं भजे तापत्रयापहम् गंभीरैर्वाक्यैर्मानैरखण्डितैः गुरुभावं व्यञ्जयन्ति भाति श्रीजयतीर्थवाक् समुत्सार्यतमस्तोमं सन्मार्गं सम्प्रकाश्य च सदा विष्णुपदासक्तं सेवे ब्रह्मण्यभास्करं ज्ञानवैराग्यभक्त्यादि कल्याणगुणशालिनः लक्ष्मीनारायणमुनीन् वन्दे विद्यागुरून् मम श्रीमध्वशास्त्रदुग्धाब्धिं धीमन्दरमहीभृता आमथ्योध्रियते न्यायामृतं विबुधतृप्तये विक्षिप्त संग्रहात् क्वापि क्वाप्युक्तस्योपपादनात् अनुक्त कथनात् क्वापि सफलोऽयं श्रमो मम। श्री गुरुभ्यो नमः। श्रीचरणेभ्यः साष्टांगं प्रणिपत्य विशिष्य एतस्मिन् क्षेत्रे आराध्य भूतस्य श्रीमद्व्यासराजतीर्थ श्रीमच्चरणैः प्रतिष्ठित सन्निधि मतः श्री हनुमन्तं च हनुमतः पादौ स्मृत्वा अत्र एवं विशिष्य अत्र क्षेत्रस्य किञ्चिदिव तत्र स्मरणम् अपेक्षितं यतोहि श्रीमन्तः विजयेन्द्रतीर्थश्रीपादाः इति साक्षात् व्यासराजतीर्थश्रीमच्चरणकरकमलसञ्जाताः ते इमे अत्र स्वकीयव्याख्यानं गुरुचरणेभ्यः समर्पितवन्तः इति तत् साक्षितया हनुमत्प्रतिष्ठापनं च अत्र कृतम् इति इदं क्षेत्रं पवित्रतममिति वयम् आशास्महे। अतः तांश्च स्मृत्वा अद्य एतस्मिन् सुसन्दर्भे चातुर्मास्य अङ्गतया आयोजितस्य अस्य न्यायामृत ख्यातिबाधा अन्यथानुपपत्ति भंग सभा या आयोजिता वर्तते तत्र आगतवद्भ्यः श्रीमद्भ्यः श्रीचरणेभ्यः सभक्तिश्रद्धं स्वागतं व्याहरामि। एवं अन्ये विद्वांसः अपि अत्र आगताः विशिष्य चेन्नैपुरतः मणिशास्त्रिणः आगताः सन्ति तेभ्योऽपि स्वागतं व्याहरामि। एवं महेश्वरन् शास्त्रिणः इति तेभ्यः एवं तत्शिष्येभ्यः सर्वेभ्योऽपि स्वागतं व्याहृत्य अस्मद् विद्वांसः ये समागताः अत्र तेभ्योऽपि स्वागतं व्याहरामि। मठपक्षतः एवं सर्वजन अपेक्षयापि स्वागतं व्याहरामि। अथ विषय प्रस्ताव पुरस्सरं यथा समयावकाशः अन्यत्र न गच्छेदिति मत्वा अधिकं न सम्भाषयामि, केवलं तत्र विषयं प्रति गन्तुम् इच्छामि इति। श्रीगुरुभ्यो नमः। तत्र आदौ किञ्चित् कालपर्यन्तं तैः अनुवादः क्रियते, अनन्तरं भवतनां विचारः। इदानीं मन्ये कः समयः? 10:00। तत्र 11:00 मया अत्र स्थीयते। ततः परं किञ्चित् कालं भवतु नाम अपराह्णे तावत् 3:00 पुनः सभा भवितुमर्हति। तस्मिन् काले विशेषतः सार्ध-5:00 तत्र विचारः सम्भावितुं शक्यते। आपादमौलिपर्यन्तं गुरूणाम् आकृतिं स्मरेत् तेन विघ्नाः प्रणश्यन्ति सिद्ध्यन्ति च मनोरथाः। अनिर्वाच्यत्व प्रकरणे प्रथमतः अनिर्वाच्यत्व लक्षणविचारः कृतः न्यायामृतग्रन्थे। तदुपरि यल्लक्षणकम् अनिर्वाच्यं निरुक्तं तल्लक्षणके किं प्रमाणमिति जिज्ञासामुखेन
वादमुखेन च अनुमानप्रमाणविषयोऽपि तत्र प्राप्तः, तत्र तद्भङ्गः अपि परिसमाप्तः। अथ इदानीम् अनिर्वाच्यत्वलक्षणं यत् सत्त्वानधिकरणत्वे सत्य असत्त्वानधिकरणत्वे सति सदसत्त्वानधिकरणत्वरूपं, तादृशे अर्थापत्तिरपि प्रमाणम् इति अद्वैतिनो वदन्ति। तत्र अर्थापत्तिशोधनार्थं न्यायमृतकाराः अर्थापत्तेः कथं तत्र प्रामाण्यम्, अर्थापत्तौ घटकपदानाम् अर्थाः कथं भवन्ति इति अस्माकं सौकर्याय कथं भवति इति मत्वा मया एकं चिन्तितं। तत्र सत्ये न बाध्येत असत्ये न प्रतीयेत इति इयम् अर्थापत्तिः। तत्र सत् पदार्थः कः, न बाध्येत इत्यत्र बाधपदार्थः कः, तदनन्तरम् असत्ये न प्रतीयेत इति एका अर्थापत्तिर्वा अथवा अर्थापत्तिद्वयं वा इति अन्यत् एतत्। तथापि असत्ये न प्रतीयेत इति असत्पदार्थः कः, यस्य निर्वाच्यत्वलक्षणघटकः, स एव अत्रापि वक्तव्यः, यतः प्रमाणं तथैव देयम्। अतः असत्पदार्थः कः, तत्परि न प्रतीयेत इत्यस्य विचारचतुष्टयं तत्र न्यायमृतकारैः कृतं। तत्र क्रमानुरोधेन प्रातः इति एवं मम अपेक्षा अस्ति। प्रातः सत्येन्न बाध्येत इत्ययम् अंशः विचार्यताम्, मध्याह्नकाले असत्येन्न प्रतीयेत इत्ययम् अंशः विचार्यताम्, यदि अवकाशः प्रातःकालीनस्य विषयस्य प्रायशः समाप्तः इति मत्वा। तत्र सत्येन न बाध्येत इत्यत्र सत्पदार्थः कः इति तत्र बहुधा विकल्पाः कृताः न्यायमृतकारैः। तत्र दोषाः अपि स्फुटतया उक्ताः, परन्तु मया इदमेव मुख्यतया गृह्यते यद् अद्वैतसिद्धौ गृहीतमिति मत्वा। तच्च अबाध्यम् इति अनन्तरं गृहीतं। प्रथमतस्तु प्रामाणिकं सत् नाम प्रामाणिकम् इत्युक्तं। सत् तत्र न्यायमृते प्रथमतः इदमुच्यते, सत् नाम प्रमाणविषयीभूतम् इति। तर्हि व्यभिचारो भवति, तस्यापि बाध्यस्यापि बाध्यत्वाकारेण प्रामाणिकत्वात् इति। तथा न सत्त्वेन प्रामाणिकत्वं विवक्षितमिति चेत् सत्त्वेन प्रामाणिकत्वे आत्माश्रयः इति दोषः उक्तः। तदुपरि तदनन्तरं ब्रह्मणि व्यभिचारश्च तथा विरुद्धता च उक्ता। एवं दोषद्वयम् अनन्तरं च अभिहितं। तत्र ब्रह्मणि व्यभिचारः कथमिति चेत् ब्रह्मणः अपि निर्विशेषत्वादिक निर्विशेषत्वविषये क्रमक्कोस्कर अनुवाद ಅಂತ ಹೇಳಿ एवञ्च बाध्ये निर्विशेषत्वे ब्रह्मभिन्नत्वम् अस्ति, तत्र व्यभिचारः। तत्र कथं प्रामाणिकत्वम् इति चेत् अन्यत्र अप्राप्तं निर्विशेषत्वं ब्रह्मगतनिर्विशेषत्वं प्रमाणान्तरप्राप्तं न भवितुमर्हति इति तत्र प्रामाणिकत्वमेव अस्ति। एवञ्च तादृश बाध्यत्वाधिकरणे अप्रामाणिकत्वस्य अभावात्
तत्र व्यभिचारो भवति, विपर्ययपरिवधानप्रसङ्गे व्यभिचारो भवति इति भावः। तदनन्तरं ब्रह्मणः स्वतःप्रकाशत्वेन अविद्यादिसाधकतया स्वतःप्रकाशमानत्वं तत्र अङ्गीकर्तव्यम् इति कृत्वा तत्र प्रमाणानाम् अप्रवृत्या न केवलं व्यभिचारः किन्तु विरुद्धता एव इति अभिहितम्। तत्र अद्वैतसिद्धौ इदमुक्तम्, एवं प्रसङ्गे अद्वैतसिद्धौ इदमुक्तं, प्रामाणिकत्वमेव सत्त्वमिति स्वीक्रियते। प्रामाणिकत्वञ्च निर्विशेषत्वादीनां नास्ति, येन व्यभिचारः भवद्भिः उच्येत। कुतः नास्ति इति चेत् प्रमाणत्वम् इदं परिष्क्रियते, तत्त्वावेदकत्वं प्रमाणत्वं। तत्त्वावेदकत्वञ्च शुद्धब्रह्मबोधक लक्षणया शुद्धब्रह्मबोधक वेदान्तवाक्यानामेव प्रमाणत्वमस्ति। तत्र च विषयत्वं वेद्यत्वं निर्विशेषत्वस्य नास्ति। तत्र तदभिप्रायवर्णनप्रसङ्गे तत्रापि इदम् अन्यत्र अप्राप्तम् उपदिश्यते ब्रह्मनिर्विशेषत्वमिति, कथं तत्र तदविषयत्वम् इति प्रश्ने प्राप्ते गुरुचन्द्रिकायाम् एवं लघुचन्द्रिकायां च इदमभिहितम्। प्रमाणमुख्यतात्पर्यविषयत्वम् इति प्रामाणिकत्वञ्च। एवञ्च निर्विशेषत्वादीनां प्रतिपाद्यत्वेपि प्रमाणमुख्यतात्पर्यविषयत्वाभावात् तल्लक्षणं निर्विशेषत्वेनागच्छति, येन बाध्यत्वं तत्र अस्ति इति व्यभिचारः प्रदर्श्येत इति। अथ च इदानीं किं लक्षणं समजनि, तत्त्वावेदक वेदान्त मुख्यतात्पर्य विषयत्वं प्रामाणिकत्वं सत्त्वं तच्च शुद्ध ब्रह्मण्येव अस्ति, न तु निर्विशेषत्वादौ ब्रह्मभिन्ने पदार्थे, अतः व्यभिचारो नास्ति। एवं तत्र उक्तं। यद्यपि मम अपेक्षा तु अस्ति, अधिकविषयाश्च तत्र सन्ति, परन्तु एकैकम् अनुसृत्य गच्छामः इति मत्या तत्र तरङ्गिण्यां किमुक्तम् इति एतत् स्वीक्रियते। तत्र तरङ्गिण्याम् अंशद्वयमुक्तं, तत्र एकांशः अस्माकम् अभीप्सितः मुख्यश्च। निर्विशेषत्वस्य अप्रामाणिकत्वे सविशेषत्वस्य प्रामाणिकत्वापातात् इति सोऽयं क्रमः बहुधा बहुस्थलेषु अनुसृतः एव वर्तते। तत्र अद्वैतीनामपि प्रतिपत्तिरपि विद्यते एव, तदस्तु नाम। परन्तु ईदृशस्य प्रामाणिकत्वलक्षणस्य इति सत्त्वरूपस्य प्रामाणिकत्वम् इति लक्षणं यद् अभिहितं, तस्य तद्भेदसाधने अर्थात् अप्रामाणिकत्वसाधने वैलक्षण्यं साधनीयम्। अर्थापत्ति अनन्तरं हेतुना बाध्यत्वेन वा अथवा दृश्यत्वेन वा सद्वैलक्षण्यं साधनीयं। तादृशसद्वैलक्षण्यं नाम प्रमाणमुख्य तत्त्वावेदक लक्षणया शुद्ध ब्रह्मबोधक वेदान्तवाक्य मुख्यतात्पर्य विषयत्वाभावः यदि जगति साध्येत तर्हि तत् अत्यन्तमिष्टं। वयमपि प्रमाणानां वेदान्तानां वा मुख्यतात्पर्यविषयत्वं ब्रह्मण्येव ब्रूमः, न तु सत्येपि जगति इति कृत्वा अत्र इष्टापत्तिः प्रधानदोषो भवति। तदनन्तरं तत्र प्रसङ्गात् अस्माभिः आलोचितम्, एवं तत्र ग्रन्थेष्वपि कण्ठकोद्वारादिग्रन्थेष्वपि ये विद्यन्ते दोषाः ते इदानीं मया उच्यन्ते। तत्र आभाससाम्यञ्च भवति। एवं चेत् कथमिति चेत् ब्रह्मापि सद्विलक्षणं, तत्र किं नाम सत्त्वम् इति चेत् बाह्यप्रत्यक्षविषयत्वं सत्त्वम् इति किञ्चित् पारिभाषिकं परिकल्प्यते। हि सत्त्वं बाह्यप्रत्यक्षविषयत्वम् अस्तु नाम, यदि तथा कल्प्येत तर्हि सत्त्वाभावः ब्रह्मण्येपि सिद्ध्येत्। एवञ्च ब्रह्मापि सद्विलक्षणं स्यात्। तत्र हेतुर्भवितुमर्हति, शब्दमात्र ग्राह्यत्वरूपहेतुर् भवितुमर्हति। एवञ्च ब्रह्म तद्विलक्षणम् अर्थात् बाह्यप्रत्यक्ष अगोचरं, कुतः शब्दमात्रगम्यत्वात् इति आभाससाम्यमिति द्वितीयो दोषो भवति। तृतीयस्तु एवं भवति, अत्र सद्वैलक्षण्यं रजते प्रथमम् अस्माभिः
ज्ञातव्यमस्ति शुक्तिरूप्ये यद्दृष्टान्तेन जगति प्रसादनीयं सद्वैलक्षण्यं तत्र ये श्रुतिमेव न जानन्ति नारिकेलद्वीपवासिनो वा अथवा अन्ये भारतदेशे अपि तेषां कृते श्रुतितात्पर्यमुख्यविषयत्वाभावः रजते अस्ति इति ज्ञात्वा तादृशसद्वैलक्षण्यं कथं जगति साधयितुं शक्नुवन्ति अद्वैतिनः अद्वैतवादिनः एवञ्च तैरपि अज्ञेयत्वं एवं सर्वजनैरपि यद् ज्ञातुं शक्यं तादृशं तत्त्वं तादृशं च सद्वैलक्षण्यं रजते उक्त्वा तादृशमेव सद्वैलक्षण्यं पुनः जगति स्थापितां नाम एवञ्च एते अस्ति अल्ल प्रलयकाले एवञ्च अर्थापत्तिः रजते सद्वैलक्षण्यसाधने स्वतन्त्रं प्रमाणं स्यात् यदि श्रुतेः अत्रैव तात्पर्यम् इति तत् तात्पर्यज्ञानाधीनत्वे अर्थापत्तेः रजते स्वातन्त्र्येण सद्वैलक्षण्यसाधने असामर्थ्यं स्यात् इति दोषः इति एवञ्च आहत्य तरङ्गिण्युक्तरीत्या इष्टापत्तिः एवं कण्टकोद्धारादिभिः उक्तरीत्या पारिभाषिक अदे आभाससाम्यं तदुपरि दुर्ज्ञेयत्वं सामान्यजनैर्दुर्ज्ञेयत्वं चतुर्थम् अस्वातन्त्र्यम् अर्थापत्तेः स्वप्रमेयसाधने श्रुतिमुखं श्रुतिसहायम् अवलम्बते इति कृत्वा अस्वातन्त्र्यं यन् न अभीप्सितमिति मत्वा एवञ्च दोषचतुष्टयं भवति यदि तत्र वादः भवति चेत् तदुपरि किं भवतु इति आलोचयामः तत्र अयं सन्तोषः अपि मया किञ्चित् स्मृतः इति कृत्वा अस्मिन् काले सौहार्देन समागताः इति विषये एव तद् चर्चनीयविषये एव ते वादं कुर्वन्ति व्यक्तिगत अभिमानः एव आवयोरस्ति इति सम्मोदाय इति तदपि स्मृतमिति मत्वा मया श्रीकृष्णार्पणमस्तु ಆನ್ ಆಗಿದೆಯಾ ಆನ್ ಆಗಿಲ್ವಾ ಶ್ರೀ ಗುರುಭ್ಯೋ ನಮಃ ಸದಾಶಿವಸಮಾರಂಭಾಂ ಶಂಕರಾಚಾರ್ಯ ಮಧ್ಯಮಾಂ ಅಸ್ಮದಾಚಾರ್ಯ ಪರ್ಯಂತಾಂ ವಂದೇ ಗುರುಪರಂಪರಾಂ पूज्यानां श्रीचरणानां पादकमलयोः साष्टाङ्गप्रणतिः निवेद्य उपस्थितान् विदुषः अभिवन्द्य प्रकृतविषये कश्चन विचारः उपस्थाप्यते। सच्चेत् न बाध्येत असच्चेन्न प्रतीयेत बाध्यते च प्रतीयते च इति कृत्वा सद्विलक्षणम् असद्विलक्षणं च भवति। रजतादौ शुक्तिरजतादौ इदं प्रथमतः सिद्धं भवति। शुक्तौ भ्रान्त्या यद् रजतं भासते तद्रजतं भासते परन्तु पश्चात् नेदं रजतम् इति बाध्यते। यदि सत्यं तर्हि तद् बाध्यं न भवेत्। अत्र तु सच्च तदेव अत्र विवक्षितमस्ति सच्चेत् न बाध्येत। यत्र सत्वं तत्र अबाध्यत्वम्। अत्र तु बाध्यत्वमेव अस्ति अबाध्यत्वं नास्ति तस्मात् सत्वं नास्ति इति विपर्यये पर्यवसानं भवति। तथा च सद्वैलक्षण्यं
सच्चेन्न बाध्येत इत्यनेन सिद्ध्यति, असच्चेन्न प्रतीयेत इति अस्ति। प्रतीति विषये तु अग्रे विचारः भविष्यति। यद् असत् तन्न प्रतीयते, यतः प्रतीयमानं सर्वमपि सत्त्वेनैव प्रतीयते। ज्ञानविषयता या अस्ति सा सत्त्वविषयता व्याप्या भवति। एवञ्च यत्र ज्ञानविषयत्वं तत्र अवश्यं सत्ताविषयत्वं वा सत्तादात्म्यविषयत्वं वा किमपि उच्यतां तथा भवति। एवञ्च असच्चेत् न प्रतीयेत, प्रतीयते च तस्मात् असन्न। तथा च सद्विलक्षणत्वम् असद्विलक्षणत्वम् इदं द्वयमपि अर्थापत्तिद्वयेन वा एकयैव वा अर्थापत्त्या सिद्ध्यति इति अद्वैतवादिनः वदन्ति। प्रकृते इदानीं तस्य अर्धांशः गृहीतः अस्ति, सच्चेत् न बाध्येत इति। असच्चेन्न प्रतीयेत पश्चात् भवतु। सच्चेन्न बाध्येत इत्यत्र सत्त्वं कीदृशं विवक्षणीयं? बहुधा विकल्पः, ते विकल्पाः प्रायेण न स्पृष्टाः। यः विकल्पः सिद्धिकारैः अभिमतः प्रामाणिकत्वम् इति, तदेव स्वीकृत्य अग्रे विचारः करणीयः अस्ति। प्रामाणिकत्वं सत्त्वं, प्रामाणिकशब्देन प्रयोगः कृतः अस्ति। प्रामाणिकत्वं यदि स्यात् तर्हि न बाध्येत। प्रामाणिकत्वं नाम किम्? सिद्धिकारैः तदेव विवृतं। तात्विकप्रमाणसिद्धत्वं, तत्त्वावेदकप्रमाणसिद्धत्वम् अत्र प्रामाणिकत्वम्। इदमेव उक्तं किल, तत्त्वावेदकप्रमाणसिद्धत्वम्। तत्त्वावेदकप्रमाणसिद्धत्वम् इति यदा उच्यते तदा एव न बाध्येत इति साधयितुं शक्यते। यतः बाध्यत्वस्य तस्य च विरोधः। अस्माकं मते प्रमाणं तत्त्वावेदकम् इति एकं, व्यावहारिकतत्त्वावेदकम् इति अपरं। व्यावहारिकत्वावेदकम् इति उच्यते। व्यवहारे सत्यम् इति प्रतीयते, व्यवहारकाले बाधो नास्ति, तावन्मात्रेणापि लौकिकः प्रमाणप्रमेयव्यवहारः प्रचलति। तर्हि अस्यां दशायां न बाध्येत इत्यत्र तु व्यवहारदशायाम् इत्यादि विशेषणं न दत्तं, किन्तु बाध्यत्वसामान्याभावः एव आपाद्यते इति कृत्वा अत्र तादृशमेव तद्विरोधि यादृशं तत्त्वं वर्तते तदेव वक्तव्यं। तथा च तत्त्वावेदकप्रमाणसिद्धत्वं बाध्यत्वसामान्यविरोधि। यत्र तत्त्वावेदकप्रमाणसिद्धत्वं तत्र बाध्यत्वं नैव भवति। इदं मया किमर्थमुच्यते? व्यावहारिकप्रमाणविषयत्वं यत्र अस्ति तत्र तु व्यवहारकालाबाध्यत्वमात्रेण उक्तसत्यत्वं निर्वहति। बाध्यत्वं तु बाध्यत्वसामान्याभावं नापेक्षते। तत् नाम बाध्यत्वे सत्यपि व्यवहारकालीनबाधाविषयत्वमात्रेण तत्सत्त्वं निर्वहति इति कृत्वा तद् सत्त्वम् अत्र न साध्यते। साधने तत् न अत्र तद्वैलक्षण्यसाधनेनापि उपयोगः नास्ति। अतः बाध्यत्वसामान्यविरोधि यत् सत्त्वमस्ति तदेव अस्माभिः तत्त्वावेदकप्रमाणसिद्धत्वम् इति उक्तम्। तत्त्वावेदकप्रमाणसिद्धं चेत् न बाध्येत इति अर्थापत्तिः इदानीं किं साधयति? तत्त्वावेदकप्रमाणसिद्धभिन्नत्वं साधयति। अस्माकं सदसद्विलक्षणत्वरूपं यत् साध्यमस्ति, अनिर्वचनीयत्वं प्रथमं साध्यं, तस्मिन् साध्ये सद्विलक्षणत्वं नाम इदमेव प्रविष्टमस्ति। इदं प्रथममिथ्यात्वप्रभृति निरूपितमस्ति। त्रिकालाबाध्यत्वं सत्त्वमिति उच्यते खलु, तत्र त्रिकालाबाध्यत्वम् इत्यस्य अयमेव अर्थः भवति बाध्यत्वसामान्यभाववत्वम्। तर्हि प्रकृते इदमेव सत्त्वं विवक्षितमस्ति। अतः अन्यस्य विकल्पस्य अत्र अवसरो नास्ति।
प्रामाणिकत्वम् इत्यस्य यदा एवं परिष्कारः कृतः तदा प्रामाणिकत्वम् अप्रामाणिकत्वेन अभिमतेऽपि भवति केनचित् रूपेण प्रामाणिकत्वम् इत्यादि विकल्पानाम् अवसरः नास्ति। इदानीम् इयमर्थापत्तिः मिथ्यात्वघटकं यत् सद्विलक्षणत्वं तत् सद्विलक्षणत्वं साधयति इति स्पष्टम्। यतः तत्र सद्विलक्षणत्वं नाम मिथ्यात्वघटकम् अनिर्वचनीयत्वघटकं सद्विलक्षणत्वं तु सत्ताजातिमद्भिन्नत्वम् इत्यादिकं न, किन्तु अत्यन्ताबाध्यं यत् यत् तदेव सत् तद्वैलक्षण्यमेव तत्र विवक्षितमिति। तथा च अत्र न बाध्येत तथा चेन्न बाध्येत इति या अर्थापत्तिः सा मिथ्यात्वघटकमेव सद्वैलक्षण्यं साधयति। अत्र पारिभाषिकत्वापत्तिः इति एकः दोषः उक्तः। क्षणम् इष्टापत्तिः इति क्षणम् इष्टापत्तेः तर्हि समाधानम् इष्टापत्तिः कथं न भवति इति अहम् अत्र निरूपयामि। इष्टापत्तिः कथम् उक्ता प्रामाणिक एतादृशतत्त्वावेदकत्वं यदस्ति तत् कुत्र अस्ति इत्युक्ते अस्माभिः प्रदर्श्यते अद्वैतिभिः प्रदर्श्यते शुद्धचैतन्यबोधकवाक्ये एव इति। परन्तु तादृशवाक्यजन्यज्ञानविषयत्वमेव इदानीं प्रामाणिकत्वमिति नोक्तम्। प्रामाणिकत्वं कुत्र अस्ति इति प्रदर्शितम् अत्र अस्ति एतादृशं तत्त्वावेदकत्वलक्षणं प्रामाण्यम् इति, न तु तादृशवाक्यजन्यज्ञानविषयत्वमेव इति। भवद्भिः इष्टापत्तिः कथम् अत्र कृता इत्युक्ते वेदान्तमुख्यतात्पर्यविषयीभूतं यत् तत्त्वमेव इदानीं सत्त्वं तद्भिन्नत्वम् अनया अर्थापत्त्या सिद्ध्यति इति भवद्भिः उक्तम्। न तत् अस्तु, तत् विचारयामः। आपादनं तु एवमस्ति, वेदान्ततात्पर्यविषयीभूतं यत् तद्भिन्नत्वं। तर्हि वेदान्ततात्पर्यविषयीभूतत्वं तु केवलं ब्रह्मण्येव अस्ति, शुद्धब्रह्मणि। तद्भिन्नत्वं तु परमतेऽपि सिद्धमेव अस्ति। परमतेऽपि वेदान्ततात्पर्यविषयभिन्नत्वं वेदान्ततात्पर्यविषयशब्देन यदि ब्रह्म स्वीक्रियते तर्हि ब्रह्मभिन्नत्वम् इत्येव पर्यवसितम्। इदञ्च ब्रह्मभिन्नत्वं प्रपञ्चे स्वीकृतमेव अस्ति इति कृत्वा इष्टापत्तिः इति उक्तम्। परन्तु एवं पश्यन्तु, इदानीम् अत्र प्रामाणिकत्वम् अत्यन्तं यत् अबाध्यं वर्तते तद्विषयकप्रमाणसिद्धत्वम् इति अस्ति। परमते यथा ब्रह्म अत्यन्तम् अबाध्यं तद्वदेव प्रपञ्चोऽपि अत्यन्तम् अबाध्यः। एवञ्च तस्य बोधकं यत् प्रमाणं तत् तन्मतानुसारेण तत्त्वावेदकं भवत्येव। नाम यादृशं तत्त्वावेदकत्वम् अद्वैतिभिर्निरुक्तं तादृशतत्त्वावेदकत्वं प्रपञ्चबोधकप्रमाणेऽपि वर्तते। तर्हि तादृशप्रमाणसिद्धत्वमेव यदा प्रपञ्चे अस्ति तदा तादृशप्रमाणसिद्धत्वाभावः यदि अनया अर्थापत्त्या सिद्ध्यति तदा मम इष्टापत्तिः इति तैः वक्तुं न शक्यते। अतः इष्टापत्तिः कर्तुं न शक्यते इति। अत एव रूपं भिद्यते खलु। तत्त्वावेदकत्वं नाम किं? वेदान्ततात्पर्यविषयीभूत मुख्यतात्पर्यविषयीभूत ब्रह्मभिन्नत्वम् इति एवं स्वीक्रियते चेत् तदानीं तद्भिन्नत्वम् आगच्छति प्रपञ्चे। परन्तु अस्माभिरुक्तरीत्या यत् तत्त्वम् अबाध्यं तत्त्वं भवति, तत्त्वावेदकं यत् प्रमाणं तादृशप्रमाणसिद्धत्वम् इति उच्यते चेत् प्रपञ्चबोधकप्रमाणमपि तत्त्वावेदकं प्रमाणमेव भवति इति कृत्वा भवतां मते तादृशप्रमाणसिद्धत्वमेव अस्ति। तद्भिन्नत्वं यदि साध्यते तदा तद् इष्टापत्तिः तत्र वक्तुं न शक्यते इति। इदानीं मया यदुक्तं तद् तत्र तेषाम् अयमाशयः आसीत्,
तत्त्वावेदकप्रमाणमुख्यतात्पर्यविषयत्वं सत्त्वम् इत्यत्र पर्यवसानं भवति। तत्त्वावेदकं प्रमाणं निर्विशेषब्रह्मबोधकश्रुतिरूपं प्रमाणं तादृशप्रमाणमुख्यतात्पर्यविषयत्वं सत्त्वम् इत्युच्यते चेत् द्वैतिनः सर्वासामपि श्रुतीनां मुख्यतात्पर्यविषयीभूतं ब्रह्मैव जगतः सत्यत्वेपि मुख्यतात्पर्यविषयत्वं नास्ति, अमुख्यतः तत्र तात्पर्यविषयत्वम् अङ्गीक्रियते। इदानीं यथा सर्वासामपि श्रुतीनां ब्रह्मण्येव समन्वयः इति द्वैतानां वादः। उदाहरणार्थम् इन्द्रसूक्तमिति यत् सूक्तं वर्तते तस्य इन्द्रदेवतायामपि तात्पर्यं वर्तते, परन्तु मुख्यतात्पर्यम् इन्द्रदेवतायां नास्ति, मुख्यतात्पर्यं तु ब्रह्मण्येव। एवञ्च तादृशतत्त्वावेदकप्रमाणं किं वा गृह्यताम्, मुख्यतात्पर्यविषयत्वं नास्ति जगतः, किन्तु ब्रह्मण एव। तस्मात् तादृशसत्त्वाभावः इष्टः अस्माकम् इत्येवं रीत्या खलु, इत्येवं रीत्या तैः प्रतिपादनं कृतं। तत्र किञ्चित् विचार्यताम्। एकः अंशः प्रमाणसिद्धभिन्नत्वं नागच्छति, प्रमाणसिद्धत्वमेव भवद्भिः स्वीक्रियते इति एतैरुक्तं। प्रमाणसिद्धत्वं यथा श्रुतं गृह्यते चेदपि मया तदेव उच्यते। आचार्यैरुक्तं अबाध्यत्वरूपं तत्त्वं नाम अबाध्यम् अबाध्यम् इति स्वीकृत्य तेन रूपेण वक्तव्यम् इत्युक्तं। मया एवम् अन्यप्रकारान्तरेण उच्यते। तत्त्वावेदकप्रमाणं यद्यत् तद्ग्राह्यभिन्नत्वम् इति अपेक्षते। तथा च किं भवति, भवन्मते जगद्ग्राहकं यत् शब्दप्रमाणं भवति खलु, तस्यापि तदेव तत्त्वावेदकप्रमाणम् इत्युक्ते तस्य मुख्यता तत्त्वावेदकप्रमाणं यद्यत् इति यदा गृह्यते तर्हि प्रपञ्चग्राहकं यत्किञ्चित् तत्त्वावेदकं वाक्यं तस्यापि तत्त्वावेदकत्वमस्ति, प्रपञ्चस्यापि तत्त्वत्वात्। तस्मात् तद्विषयभिन्नत्वं नास्ति, तद्विषयत्वमेव अस्ति। तत्रांशेपि आचार्य जगति वर्तते एव अस्माकं मते, परन्तु इष्टापत्तिः अन्यांशे मया उच्यते। भवद्भिः एवं मया यदुक्तं तदेव भवद्भिः स्वीकर्तव्यम्। इष्टापत्तिकरणार्थं यद् अपेक्ष्यते तत् मया प्रथमतः उक्तं। यदि वेदान्ततात्पर्यविषय मुख्यतात्पर्यविषयभिन्नत्वम् एतत् साध्यते चेत् तदानीम् इष्टापत्तिर्भवति। परन्तु तत्त्वावेदकं यत् तत् प्रमाणं तादृशप्रमाणसिद्धभिन्नत्वम् इति उच्यते चेत् तदानीं तत्त्वावेदकं प्रमाणं वेदान्त एव एकं भवति इति भवन्मते नास्ति। भवन्मते तु मया अनुद्यते, तैः अनूदितविषयः मया अनुद्यते, तर्हि सम्यक् चेत् तर्हि तेषाम् आशयः अस्माकं संवादार्थं सजातीयसंवादः अपेक्षितः। तदर्थं मया गुरुचरणानाम् आशयः मया अवगतः, तदर्थं किञ्चित् वदामि। अत्र यत् कार्तिकशर्मा एवम् अत्र प्रामाणिकत्वम् इति यत् सखण्डं स्वरूपं तस्मिन् सखण्डे स्वरूपे मुख्यतात्पर्यविषयतायाः घटनं कृत्वा भवद्भिः इष्टापत्तिः आपादिता। गुरुचरणैः किमुच्यते तथैव उक्तं न अत्र भवद्भिरुक्तं गुरुचन्द्रिकायाम् उक्तमिति। मया गुरुचन्द्रिका न दृष्टा, लघुचन्द्रिका दृष्टा। लघुचन्द्रिकायां प्रामाणिकत्वं प्रमाणमुख्यतात्पर्यविषयत्वम् अस्ति, प्रमा इति वर्तते। इदानीं एवम् अत्र किं तात्पर्यम् अवगम्यते, गुरुचरणानां वाक्यश्रवणोत्तरमपि इदं यदि समन्वयः क्रियते तर्हि गुरुचरणानामपि अयम् आशयः, तत्र प्रामाणिकत्वम् इत्यत्र स्वरूपे विषयताप्रवेशः नापेक्षितः,
किन्तु प्रमाणसिद्धत्वमेव अपेक्षितं तत्त्वावेदकप्रमाणसिद्धत्वं न विषयता इत्युक्ते शाब्दबोधनिरूपितविषयता स्यात् तात्पर्यनिरूपितविषयता अन्या शाब्दबोधनिरूपितविषयता च अन्या तर्हि प्रमाणसिद्धत्वं नाम तत्त्वावेदकप्रमाणसिद्धत्वं सा च विषयतारूपा अस्तु परन्तु तत् कुत्र अस्ति इति ज्ञातव्यं चेत् तत्र मुख्यतात्पर्यविषयता परीक्षणीया तर्हि मुख्यतात्पर्यविषयत्वं यत्र अस्ति तत्र एतादृशं प्रमाणसिद्धत्वम् अस्ति इदानीम् इष्टापत्तिः कुतः नापादयितुं शक्यते अनिष्टमेव आपाद्यते इति कृत्वा यतोहि इदं पारमार्थिकसत्त्वविरोधि भवति वा इति द्रष्टव्यं लक्षणं लक्षणे किं घटकं किं परिचायकम् इति विविच्य उच्यते चेत् भवद्भिः तर्हि लक्षणघटकपदार्थैः यदि इष्टापत्तिरस्ति चेत् अस्ति इति ब्रूमः नास्ति चेत् नास्ति इति ब्रूमः किं लक्षणम् इदानीं लक्षणम् इति प्रश्ने कृते लघुचन्द्रिकायाम् इदमुत्तरं दत्तं प्रामाणिकत्वं प्रमाणमुख्यतात्पर्यविषयत्वम् इति एवञ्च तात्पर्यं तावत् शब्दस्यैव भवति इति तैः तत् स्वीकृतं किमिति चेत् लौकिकजगद्बोधकशब्दानामपि तत्त्वावेदकत्वं भवति परन्तु तत्र मुख्यविषयत्वं ब्रह्मणः न भवति इति तैः तत् स्वीकृतम् एवञ्च शब्दतात्पर्यविषयत्वम् त्यक्त्वा उच्यतम् गुरुचरणैः उक्तस्य अंशस्य मया अवगमः एवं कृतः यदि प्रमाणं किमिति लक्षणमुखेन उच्यतां तावन्मात्रं मम एवं मम इदानीं ग्रन्थः तत् तिष्ठतु इदानीं मम तु एवं भाति प्रमाणसिद्धत्वं नाम तत्त्वावेदकप्रमाणसिद्धत्वं प्रमाणेन सिद्धिति नाम प्रमाणजन्यप्रमाविषयत्वं तर्हि तत्त्वावेदकप्रमाणं तत्त्वमस्यादिवाक्यं तादृशतत्त्वमस्यादिवाक्यजन्यशाब्दबोधः अखण्डाकारावृत्तिः तादृश अखण्डाकारवृत्तिनिरूपितविषयता ब्रह्ममात्रपर्याप्ता न तु निर्विशेषत्व ब्रह्म इति उभयपर्याप्ता ब्रह्मणि एव अस्ति सा च पर्याप्तविषयता कथम् अस्माभिः ज्ञातव्या मुख्यतात्पर्यविषयत्वेन यत्र यत्र तत् मुख्यतात्पर्यविषयत्वं तत्र तत्र तत्त्वमस्यादिवाक्यजन्य अखण्डाकारवृत्तिनिरूपितविषयता यदि एवमस्ति यदि इतः परम् इदं वैलक्षण्यम् इयञ्च विषयता पारमार्थिकसत्त्वविरोधिनी भवति वा इति द्रष्टव्यम् अवश्यं भवति अवश्यं भवति यतोहि इदानीं बाध्यत्वेन यदा विषय ಬೇರೆ ಬೇರೆ ಹೊರಟೋಗುತ್ತೆ बाध्यत्वं जगति वर्तते इति एतादृश इत्युक्ते अबाध्यत्वाभावपर्यवसानेन यदा एतादृश तत्त्वावेदकप्रमा इदानीं पारिभाषिकत्वदोषः नास्ति तात्पर्यादिकं न खण्डितं तर्हि अबाध्यत्वाभावपर्यवसानेन बाध्यत्वेन यदा एतादृशं तत्त्वावेदकप्रमाणसिद्धत्वं लभ्यते तर्हि अवश्यं तस्य पारमार्थिकत्वं विहन्यते बाध्यते पारमार्थिकं चेति कथं बाध्यत्वमस्ति एतादृशं च लभ्यते सखण्डं तर्हि सिद्ध्यत् इदं सखण्डं स्वरूपं पारमार्थिकत्वं यदि घातयति तर्हि इष्टापत्तिः न वक्तुं शक्यते इति आशयः श्रूयतां लक्षणे तत्त्वावेदकप्रमाण वेद्यत्वम् इत्याकारके वेद्यत्वं सिद्धत्वम् एकमेवेति मत्वा यदि मुख्यतात्पर्यविषयत्वं वा अथवा निर्विशेषत्वे अविद्यमान अखण्डाविषयता इत्यादि यत्किमपि उच्यते चेत् तर्हि तादृश अखण्डविषयता अभावः अखण्डनिरूपितविषयता इति लक्षणे निवेश्यते चेत् पूर्यते लक्षणे निवेश्यते चेत् तादृशलक्षणघटकपदार्थ अखण्डाख्यवृत्ति अस्ति अखण्डवृत्तिरस्ति खलु तादृशवृत्तिविषयत्वाभावसाधने जगति पुनः इष्टापत्तिस्तिष्ठति अखण्डाख्यवृत्तेः कथमयं विषयो भवति मास्तु इति यदि न निवेश्यते चेत् तर्हि किं लक्षणं सम्पन्नम् एवञ्च निर्विशेषत्वे ब्रह्मणि च यत् साधारणं विषयत्वं तद् लक्षणघटकम् अभूत् खलु यदा निर्विशेषत्वे ब्रह्मणि च साधारणं किञ्चित् विषयत्वं साधारणं नाम सामान्यमिति नार्थः विषयत्वम् उभयत्रापि भवितुमर्हति यद् तादृशं विषयत्वम् इति यदि लक्षणघटकं तर्हि मया इदं नोक्तं तत्त्वावेदकं मानम् अस्माभिः वेदान्तोपि तत्त्वावेदकं मानमिति स्वीक्रियते प्रत्यक्षमपि तत्त्वावेदकं मानमिति स्वीक्रियते इति तत्र विमर्शो न क्रियते एवञ्च लक्षणे तत्त्वावेदक वेदान्तवाक्य इति नास्ति मास्तु नाम परन्तु तत्त्वावेदकप्रमाणविषयत्वं प्रमाणविषयत्वं च प्रमाणजन्यप्रमाविषयत्वं
विषयत्वमिति अनन्तरं ततः प्राक् अस्मि खलु इदानीं तदिति एवञ्च प्रमाणजन्यप्रमाविषयत्वरूपं वा तद्घटितं साक्षात् विषयत्वमिति वा यत्किमपि स्वीक्रियतां यदि तन्निर्विशेषत्वे अस्ति तर्हि व्यभिचारो भवति यदि निर्विशेषत्वे नास्ति इत्येतदर्थं यत्किञ्चित् उच्यते विशेषणतया यत्किञ्चित् दीयते अखण्ड इति रूपेण वा अथवा लघुचन्द्रिकोक्तदिशा अथवा गुरुचन्द्रिकोक्तदिशा प्रमाणमुख्यतात्पर्यविषयत्वम् इति निवेश्यते तर्हि निर्विशेषत्वादौ तत्रैव व्याख्यानमपि कृतम् अतिप्रसङ्गो न भवति अनेन इति एवञ्च अवान्तरतात्पर्यविषयत्वेपि निर्विशेषत्वादीनां न प्रामाणिकत्वं कुतः कुतो न प्रामाणिकत्वं तेषाम् अवान्तरतात्पर्यविषयत्वात् लक्षणे न निविष्टं खलु मुख्यतात्पर्यविषयत्वं तर्हि अतिव्याप्तिर्भवति तर्हि तेषामप्ययमाशयः सञ्जातः नाम ग्रन्थकाराणामप्ययमाशयः लक्षणे एव तत्त्वावेदकमित्यत्र वेदान्तवाक्यमिति न उच्यते अबाध्यविषयकत्वं तथैव अबाध्य तावत् तत्र क्षुद्रोपद्रवो न क्रियते एवञ्च अबाध्यविषयक प्रमाण मुख्यतात्पर्यविषयत्वं तच्च शुद्धब्रह्मण्येव अस्ति इति चेत् वयं स्वीकुर्मः सर्वेषां प्रमाणानाम् एतैरुक्तरीत्या यद्यत् इति तत्रापि विशेषणं दत्तं यद्यत् प्रमाणं भवति सर्वेषामपि मुख्यतात्पर्यविषयत्वं लौकिक वैदिक भेद भिन्न वर्णात्मक इत्यादि राघवेन्द्र तीर्थ श्रीमच्चरणैः इदम् अभिहितं लौकिक वाक्यानामपि मुख्यतात्पर्यविषयत्वं भगवत्येव अस्ति इति अस्माकम् आशयः एवञ्च लौकिक वाक्यानां तात्पर्यं यत्र कुत्रापि भवतु यत्र कुत्रापि भवति वाक्यस्य एव भवति न तु अवाक्यस्य मया पूर्यते प्रमाणान्तरं दीयते मम आशय एवञ्च आचार्य इष्टापत्ति प्रसंगे प्रमाणं दातव्यमिति नास्ति नियमः ततः मया उक्तं लौकिक वैदिक भेद वेदैश्च सर्वैरहमेव वेद्यः इत्यादिषु सर्ववा गोचरत्वं ब्रह्मणि स्वीकुर्मः मुख्यतात्पर्यविषयत्वं समाकर्षादिन्यायेन बहुधा न्यायाः तत्र प्रदर्शिताः ब्रह्मसूत्राणि च तत्र सन्ति तदपेक्षितं चेत् तत्र गच्छति विषयः इति मत्वा तत्र न मया गतम् एवञ्च तत्त्वावेदक अबाध्यविषयक प्रमाणं वेदान्तादिरूपं यत्किमपि यत् तत् सर्वमुख्यतात्पर्यविषयत्वं ब्रह्मण्येव अस्ति इति स्वीकृतत्वात् तद्विषयत्वाभावस्य जगति साधने पुनः इष्टापत्तिः तथैव अवतिष्ठते इति यद्यद् इत्युक्तं तत्रापि मया समाधानम् उक्तमिति मन्ये इदानीं महेश्वरमहोदयेन किमुक्तम् एतदुपरि प्रथमतः अयमेकः अंशः स्पष्टीकर्तव्यः प्रमाणमुख्यतात्पर्यविषयत्वम् इति यदा उच्यते तदा प्रमाणशब्देन शब्दप्रमाणमेव एकं स्वीकार्यं स्यात् यतः अन्येषां प्रमाणानां तात्पर्यम् इति किमपि न भवति तदा तात्पर्ये मुख्यत्वं किम् इति विचारः तिष्ठतु अग्रे मया तु ततः प्राक्तने स्थित्वा इदमुक्तं प्रामाणिकत्वं नाम तत्त्वावेदकप्रमाणसिद्धत्वम् इति यदा उच्यते तदा तत्त्वावेदकप्रमाणं नाम यस्य वस्तुनः कदापि बाधो न सम्भवति तादृशस्य वस्तुनः बोधकं प्रमाणं तर्हि तादृशप्रमाणसिद्धत्वम् इदमेव प्रामाणिकत्वं विवक्षितं तच्च प्रमाणं किं भवति इति एकत्र उदाहरणं किञ्चित् प्रदर्शनीयं चेत् परिचयार्थं वेदान्तवाक्यम् अस्मद्रीत्या भवद्रीत्या तु सर्वमपि प्रमाणं तादृशमेव अबाध्यविषयकम् इति कृत्वा तादृशप्रमाणसिद्धभिन्नत्वं तस्मिन् यदि भवति तर्हि इष्टापत्तिः कर्तुं न शक्यते इति मम आशयः निवेदितः इदानीम् एतदुपरि लघुचन्द्रिका गुरुचन्द्रिका विषयः यः अस्ति तस्य परिशीलनं पश्चात् भवतु एतस्य साक्षात् उत्तरं भवद्भिः किमुच्यते यदि अद्वैतसिद्धेः यथाश्रुत अर्थानुसारेण एतादृशं प्रामाणिकत्वं स्वीकृत्य तद्भिन्नत्वं यदि अर्थापत्या साध्यते तदा एतदुपरि भवताम् आशयः कः वर्तते तत्रैव मया उक्तं लघुचन्द्रिकायां वा अथवा लघुचन्द्रिकायां गुरुचन्द्रिकायाम् इति मास्तु तस्य विवरणम् अस्माभिः करिष्यते परन्तु इदानीं मया यदुक्तं प्रामाणिकत्वं प्रमाणसिद्धत्वं
इत्येतावदेव उच्यते चेत् अद्वैतवेदान्तेपि अवान्तरतात्पर्येण निर्विशेषं परं ब्रह्म इत्यादि वाक्यानां ब्रह्म निर्विशेषत्वादौ विषयत्वं वेदान्तजन्यवृत्तिविषयत्वम् अस्ति इति तत्र अतिव्याप्तिर्भवति, प्रामाणिकत्वस्य अतिव्याप्तिर्भवति इति एतत् परिहाराय भवद्भिरेव अर्थात् भवत्पूर्वव्याख्यानकारेरेव इदं स्वीकृतं। यदि तद् मुख्यतात्पर्यविषयत्वम् इति त्यज्यते चेत् त्यज्यते चेत् तर्हि तैरुक्तदोषः एव तिष्ठति खलु। तत्परिहारः कथं नाम अवान्तरतात्पर्यविषयत्वं निर्विशेषत्वस्य अस्ति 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 नास्ति इति न पृच्छा एव, अस्ति तैरुक्तं स्वीकृतं च। अतः अवान्तरतात्पर्य मुख्यविषयत्वात् प्रमाणसिद्धत्वं नाम किं? प्रमाणजन्यसिद्धिसामान्यविषयत्वं तच्च ब्रह्मणीव निर्विशेषत्वेऽस्ति इति प्रामाणिकत्वमस्ति, बाध्यत्वं च अस्ति। व्यभिचारः येन बाध्यते च अयम्, अतः न प्रामाणिकमिति वक्तव्यं। बाध्यते च अयं निर्विशेषत्वमिदं, परन्तु प्रामाणिकमेव इति तत्र। अपि च भवद्भिरपि इदं प्राक् अङ्गीकृतमासीत्। तत्त्वावेदकत्वम् अस्मन्मते द्विविधम् अस्ति, व्यावहारिकतत्त्वावेदकत्वम् एवं शुद्धब्रह्मबोधक सर्वथा अबाधितविषयकतत्त्वावेदकत्वम् इति। एवञ्च यदि तत्त्वावेदकत्व सामान्यम् अत्र तत्त्वावेदकशब्देन स्वीक्रियते तर्हि अतिव्याप्तिः भवति। तथा न स्वीकर्तव्यं चेत् विशेषपदोपादानं कर्तव्यं। तदेव उक्तं गुरुचन्द्रिकाकारैः, तदा इष्टापत्तिः भवति। भवद्भिः इदानीं यत् पृष्टम् एवं पृष्टमस्ति। भवतां रीत्या प्रामाणिकत्वं नाम तत्त्वावेदकप्रमाणसिद्धत्वम् इति अस्तु, परन्तु लघुचन्द्रिकाकारैः तत्त्वावेदकं प्रमाणम् इति वेदान्तं स्वीकृत्य तादृशप्रमाणसिद्धत्वं निर्विशेषत्वादौ अपि भवति इति कृत्वा तद्वारणार्थं मुख्यतात्पर्यविषयत्वम् इति प्रवेशितं। तत्प्रवेशादेव तद्भिन्नत्वमेव खलु इदानीं स्थापनीयमस्ति, तद्भिन्नत्वं। तर्हि अस्माभिरपि वेदान्तमुख्यतात्पर्यविषयत्वं ब्रह्मण्येव अङ्गीक्रियते, वेदैश्च सर्वैः अहमेव वेद्यः इति अस्ति। तर्हि तद्भिन्नत्वम् अस्माकम् इष्टापत्तिविषयः इति। परन्तु लघुचन्द्रिकाकारैः गुरुचन्द्रिकाकारैर्वा एतदर्थं मुख्यतात्पर्यविषयत्वम् इति नोक्तं। तत् किमर्थमुक्तम् इति अहं वदामि अग्रे। इदानीं किं भवति, लघुचन्द्रिकाग्रन्थः एवं योजनीयः, गुरुचन्द्रिकाग्रन्थः प्रामाणिकत्वं मया यत् प्रागुक्तं तत्त्वावेदकप्रमाणसिद्धत्वम् इत्येतदेव। तत्त्वावेदकप्रमाणसिद्धं किं भवति इत्युक्ते तत्र एकमेव उदाहरणं वक्तव्यं भवति। लघुचन्द्रिकाकारीरेव प्राक् निरूपितमेव मया उच्यते, अन्यत् किमपि नोच्यते। महावाक्यजन्यं ज्ञानस्य महावाक्यजन्यज्ञानस्य यो विषयः स एव अत्यन्तम् अबाधितः इति। तर्हि महावाक्ये एव अस्माभिः तत्त्वावेदकत्वलक्षणं प्रामाण्यम् अङ्गीक्रियते, परन्तु तत्त्वावेदकत्वलक्षणं प्रामाण्यं कीदृशं वक्तव्यं, तत् केवलं तादृशब्रह्मावेदकत्वम् इति रूपं न वक्तव्यं, तन्न वक्तव्यं। तद् यदि परमते अन्यत्रापि अस्ति तदापि तदपि स्वीकर्तव्यमेव, तत् स्वीकृत्य अस्माभिः भाषितुं शक्यते। अन्यथा ब्रह्मभिन्नत्वम् इत्युक्ते पर्याप्तं किल, शुद्धब्रह्मभिन्नत्वम् इति एतावत् तस्मात् किं वक्तव्यं, तत्त्वावेदकत्वलक्षणं प्रमाणम् इति यदि महावाक्यं स्वीक्रियते तदा तादृशवाक्यजन्यज्ञानविषयत्वं प्रपञ्चे वा निर्विशेषत्वे वा कुत्रापि न भवति। इदं स्वयं ग्रन्थकारेरेव उक्तमस्ति। तस्मात् तद्भिन्नत्वं यदि उच्यते तर्हि प्रपञ्चे साध्यते चेत् अवश्यम् इदं भवति। परन्तु तत्त्वावेदकप्रमाणम् इति पदेन किं स्वीकर्तव्यं, कीदृशम् उभयमतसाधारण्येन स्वीकर्तव्यम् इति लघुचन्द्रिकाकारैः निरूपितं। सत्यं सर्वं
अबाध्यम् इति वा सत्यं सर्वं वाच्यम् इति वा बोधकं यत् प्रमाणमस्ति वाच्यमिति अस्तु चिन्ता नास्ति सत्यं सर्वं वाच्यम् इति वा सत्यं सर्वम् अबाध्यम् इति वा यद्वाक्यं तादृशवाक्यजन्य तादृशवाक्यजन्यो यो बोधः उभयसम्मतं वाक्यं स्वीकर्तव्यं वाक्यजन्य बोधविषयतात्वेन रूपेण बोधविषयत्वं स्वीकृत्य तद्भिन्नत्वम् अस्माभिः सद्भिन्नत्वं लक्षणे घटकम् इति पूर्वं निरूपितं लघुचन्द्रिकायाम् एवं चेत् सत्यं सर्वम् अबाध्यम् इति वा सत्यं सर्वं वाच्यम् इति वा यत् यः शब्दः वाक्यमस्ति तादृशवाक्यजन्य बोधविषयत्वं परमते प्रपञ्चे अस्ति वा न वा सत्यं सर्वं वाच्यम् अस्ति तर्हि तादृशवाक्यजन्यबोधविषयता यदा सर्वस्मिन् प्रपञ्चे अस्ति तर्हि तद्वद्भिन्नत्वं न आयाति अतः इष्टापत्तिः कर्तुं न शक्यते मम प्रामाणिकत्वम् इति पदेन तदेव विवक्षितं केवलं तत्त्वमसि इति वाक्यजन्यज्ञानम् इति एव न तत्र सत्त्वनिवेशः एवं कृतः सदसद्विलक्षणत्वम् इत्यत्र सत्त्वस्य निवेशः इत्थं कर्तव्यः कथं तदेव सत्त्वं नाम कालत्रयाबाध्यत्वम् इति यथा श्रुतं मूले अस्ति तर्हि कालत्रयाबाध्यत्वम् इत्युक्ते कीदृशं तत्र बाध्यत्वं घटकीकृतम् इति प्रष्टव्यं तदा ज्ञाननिवर्त्यत्वम् इत्युच्यमाने इतरांशवैयर्थ्यम् इत्यादिकम् आशङ्क्य अथवा प्रतिपन्नोपाधो त्रैकालिकनिषेध कथमिति न तत्र किम् उक्तमिति तदेव उच्यते अतः किं कृतं सत्त्वं नाम सत्यं सर्वं वाच्यम् इत्येतत् वाक्यजन्या या धीः तादृशधीविषयत्वं तां धियं तद्व्यक्तित्वेन स्वीकृत्य तादृशधीविषयत्वं लाघवाय यतः सत्यम् इत्युक्ते सत्यम् इति सत्यपदघटितवाक्यजन्यधीः विषयः सत्यम् इति एवं रूपेण विषयः सत्यम् इति सामान्यरूपेण निर्वचनं तस्य कश्चन परिष्कारः अपेक्षते इति कृत्वा तथा कृतं तावदेव केवलं पदेन धी वाक्यार्थबोधो न जायते तस्मात् उद्देश्यविधेयभावापन्नं शाब्दबोधं सम्पादयितुं सत्यं सर्वं वाच्यम् इत्येवं वाक्यप्रयोगः कृतः तर्हि किं तद्विषयत्वाभावसाधनमात्रे एतादृश अवाच्यं जगदित्यभूत् उच्यते तत्र वाच्यम् इत्यत्र तात्पर्यं नास्ति वाच्यमिति वा ज्ञेयम् इति वा अबाध्यमिति वा तत्र किञ्चित् तावदेव जगद् अवाच्यम् इत्येतावता न हि जगत् सद्विलक्षणमिति ज्ञानम् अभवत् अवाच्यं वाच्यम् इति तात्पर्यं नास्ति अन्यद् उच्यते भवद्भिः वचनवृत्तिविषये न तेन सम्यक् उक्तं सत्यं सर्वं वाच्यम् इति वाक्यजन्यधीविषयत्वं प्रपञ्चे अस्ति वा न वा अस्ति चेत् तद्भेदः तत्र तस्मिन् नास्ति इदानीम् अवाच्यत्वं सिद्ध्येत् इति न तादृशधीविषयतावद्भिन्नत्वं साध्यते अस्माभिः एतादृशवाक्यजन्य धीविषयत्वं यत् तदेव अत्र सदसद्विलक्षणत्वम् इत्यत्र प्रविष्टं सत्त्वं तद्भिन्नत्वं तदेव प्रामाणिकत्वम् इति इदं प्रामाणिकत्वं तत्र सर्वमिति तत्र अद्वैतमतरीत्या तत्त्वावेदकं भवति महावाक्यं तादृशमहावाक्यजन्यधीविषयत्वम् इदं हि सत्त्वं भवति तत्तु निर्विशेषत्वादौ नास्ति किन्तु ब्रह्मण्येव अखण्डाकारा या वृत्तिर्जायते तादृशवृत्तिरूपाधीरेव तादृशमहावाक्यजन्यधीः तद्विषयत्वं शुद्धब्रह्मण्येव निर्विशेषत्वादौ नास्ति एवमङ्गीकारे तु निर्विशेषत्वस्य प्रामाणिकत्वं न स्यात् निर्विशेषत्वस्य प्रमाणसिद्धत्वं नास्ति इत्यायातं निर्विशेषत्वं न प्रमाणसिद्धं किन्तु अप्रामाणिकम् अप्रामाणिकं चेत् अङ्गीकुर्मः इष्टापत्तिः निर्विशेषत्वसिद्धिर्न स्यात् अपि च तत्र लघुचन्द्रिकायां गुरुचन्द्रिकायां वा तत्र तात्पर्यविषयत्वपर्यन्तानुधावनं कृतमस्ति
तत्र तात्पर्यविषयत्वपर्यन्तानुधावनं यदा क्रियते तर्हि अस्माभिः इष्टापत्तिरुच्यते। इष्टापत्तिकथनं तत्रैव, यतोहि तत्र तादृशमहावाक्यजन्यतत्त्वावेदिकप्रमाणं भवन्मतरीत्या भवति किञ्चित्, अस्मन्मतरीत्या तु तत्त्वावेदिकं प्रमाणं सर्वमपि भवति, नाम सर्वोऽपि शब्दः तत्त्वावेदिकप्रमाणं भवति। अतत्त्वावेदिकशब्दः नास्ति इति न ब्रूमः, परन्तु तत्त्वावेदिकाः शब्दाः महावाक्यभिन्नाः उच्यते। अन्त द्वैतमतरीत्या तु तत्र सर्वे शब्दाः तत्त्वावेदिकाः इत्येव स्वीक्रियन्ते। अस्मन् मते तावत् किञ्चित् तत्र सूक्ष्मप्रमेयं वर्तते। तत् नहीं, भवदुक्तरीत्या यदि विचारः क्रियते तर्हि पारिभाषिकं न, वञ्चकवाक्यादिसाधारण्येन तत्त्वावेदिकत्वं नास्ति। तत्त्वावेदिकत्वं हि अतएव मया उक्तं लोकदृष्ट्या तत्त्वावेदिकशब्दः अतत्त्वावेदिकशब्दः इति विभागो वर्तते। शब्दः इति वाक्यं स्वीकर्तव्यं वा पदं वा? पदं वर्णोऽपि पदं वर्णो वा अस्माकं नहीं मतं तैः एवं प्रसङ्गः अनुद्यते। तत्र किं प्रमाणमिति अन्यविचारः। मास्तु तत्र सिद्धान्ते कः विचारो भवति नाम, परन्तु तत्त्वावेदिकशब्दाः अतत्त्वावेदिकशब्दाः इति लोके विभागः भवति। लौकिकवस्तुषु एतद्बोधकं तत्त्वावेदिकम्, एतद्बोधकम् अतत्त्वावेदिकम् इत्येव विभागः भवत्येव। परन्तु यदि भवद्भिः तत्त्वावेदिकप्रमाणपदेन महावाक्यानि गृहीत्वा तादृशमहावाक्यजन्यधीविषयत्वम् इदं हि सत्त्वम् इत्युच्यते, तर्हि तर्युक्तरीत्या निर्विशेषत्वस्य तादृशप्रमाणसिद्धत्वं नास्ति। अतः निर्विशेषत्वस्य अप्रामाणिकत्वं स्वीकर्तव्यं भवति। एवं निर्विशेषस्य अप्रामाणिकत्वमिति मन्ये। एतद् दोषपरिहारार्थमेव तत्र मुख्यतात्पर्यविषयत्वपर्यन्तानुधावनं कृतमस्ति। मुख्यतात्पर्यविषयत्वपर्यन्त अनुधावने कृते खलु अयं दोषः। विशेषत्वे व्यभिचारः उक्तः खलु, प्रेतां निर्विशेषत्वम् आदाय प्रामाणिकत्वम्। निर्विशेषत्वे मुख्यतात्पर्यविषयत्वं नास्ति, अयं दोषः तिष्ठत्येव इति तेषाम् अभिप्रायः। तत्रापि परिहारो उच्यते इति तेषाम् आशयः। मुख्यतात्पर्यनिर्विशेषत्वे तादृशमुख्यतात्पर्यविषयत्वं नास्ति, मुख्यतात्पर्यविषयत्वं ब्रह्मशुद्धब्रह्मण एव। तस्मात् कारणात् एतादृशसत्त्वं तु जगति नास्ति इत्यभिप्रायेण यदि विचारः क्रियते तदानीमपि निर्विशेषत्वस्य अप्रामाणिकत्वं कथं परिह्रियते? व्यावहारिकं प्रामाणिकत्वं पर्याप्तं। निर्विशेषत्वस्य व्यावहारिकं प्रामाण्यं नाम अतत्त्वावेदिकप्रमाणसिद्धत्वम् इत्यर्थः। तद्विषये विचारः भवतु। एकम् अहं निवेदयामि। निर्विशेषत्वं यदस्ति तत् वेदान्तवाक्य मुख्यतात्पर्यविषयो न भवति इत्येतावन्मात्रेण निर्विशेषत्वस्य अप्रामाणिकत्वं न भवति। कथम् इति वदामि। घटो नीलः इति वाक्यमुख्यतात्पर्यविषयत्वं ब्रह्मणि नास्ति, तावता तद् अप्रामाणिकं भवति वा? घटो नीलः इति मुख्यतात्पर्यविषयभिन्नत्वं पटे वर्तते, तावता तद् अप्रामाणिकं भवति वा? यतः प्रामाणिकत्वं नाम किम् इति तच्चिन्तनीयमस्ति। अस्य वाक्यस्य कुत्र तात्पर्यम् इति विशिष्य यदा वक्तव्यमस्ति तदा किं बोधेच्छया इदं वाक्यम् आगतमस्ति इत्येतत् निर्णीय तदनन्तरं उच्यते। तत् मध्ये किञ्चित् यद्यपि घटो नीलः इति वाक्यमुख्यतात्पर्यविषयत्वं ब्रह्मणः नास्ति, तस्मात् एतद् वाक्यमुख्यतात्पर्यविषयत्वं ब्रह्मणो नास्ति इति कृत्वा ब्रह्मणः अप्रामाणिकत्वं भवति वा इति प्रश्नः कृतः। परन्तु
घटो नीलः इत्येतत् एकमेव वाक्यं नास्ति। किञ्चित् तत्त्वावेदकं तत्र किञ्चित् वाक्यं सत्यं नामनन्तं ब्रह्म इत्यादि वाक्यं तत्त्वावेदकं वर्तते खलु। तत्त्वावेदक किञ्चिद् वाक्यजन्यधीविषयत्वे सति तत् सामान्याभावः वक्तुं न शक्यते। अतो हेतोः घटो नीलः इति वाक्यजन्यप्रमाविषयत्वं ब्रह्मणो नास्ति इति कृत्वा ब्रह्मणः अप्रामाणिकत्वं स्यात् इत्यापत्तिः कर्तुं न शक्यते। तत्र तत्त्वावेदकानि यानि वाक्यानि वर्तन्ते तद् वाक्यजन्यधीविषयत्वसामान्याभावः तत्रैव परिवर्तनं। समीचीनं तत्तु समीचीनं मयापि तत् स्वीक्रियते। तत्त्वावेदकं यद्यत् प्रमाणमस्ति तादृशप्रमाणसिद्धत्वाभावः सामान्यभावः एव तत्र विवक्षितः, तत्र सन्देहो नास्ति। तत्त्वावेदकं प्रमाणम् एकमेव वर्तते इति न, बहूनि वाक्यानि तादृशानि भवेयुः। परन्तु तस्य परिचायकतया अस्माभिः किमुच्यते, यद् अस्माकं मतरीत्या नाम सिद्धान्तः कीदृशः वर्तते, शुद्धं ब्रह्म एकमेव अबाध्यं, सर्वदा अबाध्यम्। उपहितप्रभृति सर्वमन्यत् बाध्यं। किञ्चित् व्यवहारकाले अबाध्यं, किञ्चित् व्यवहारकालेपि बाध्यं भवति, तत् प्रातिभासिकम्। अनया रीत्या व्यवस्थां स्वीकृत्य वयं यदा गच्छामः तदा तत्त्वावेदकत्वलक्षणं प्रामाण्यं मया प्रथमं यदुक्तं शुद्धतत्त्वावेदकं यदस्ति शुद्धब्रह्मावेदकं तस्मिन् उदाहरणरूपेण मया प्रदर्श्यते, न तु तादृश महावाक्यजन्यज्ञानविषयभिन्नत्वम् इत्येवं मया न रोचते। तेन रूपेण इदं साध्यं न क्रियते। तत्त्वावेदकं प्रमाणं नाम इदं मया प्रदर्श्यते, तादृशज्ञानविषयत्वं प्रामाणिकत्वम् इदं तत्र प्रसिद्धमस्ति। नाम सर्वथा अबाध्यमेव खलु तत्त्वं नाम सर्वदा अबाध्यं। तर्हि निर्विशेषत्वादि सामान्यबोधकश्रुतीनां तत् प्रामाणिकत्वं कथं समर्थ्यते उच्यते। अत एव निर्विशेषत्वबोधकं यद् पदं यदस्ति वाक्यमेकं स्वीकुर्मः, निर्विशेषं ब्रह्म इति वाक्यं स्वीकुर्मः। अस्मिन् वाक्ये तु ब्रह्मणि निर्विशेषत्ववैशिष्ट्यबोधने तात्पर्यमस्ति। निर्विशेषत्ववैशिष्ट्यबोधने यदि तात्पर्यमुच्यते अस्य वाक्यस्य, तर्हि स्वयमेव श्रुत्यन्तरेण विरोधः आयाति, एतत् श्रुतिविरोधोऽपि आयाति। यदा निर्विशेषत्वरूपः विशेषः तस्मिन् तिष्ठति इति कृत्वा, अतः किं वक्तव्यं, निर्विशेषत्वबोधकवाक्यस्य यदा विशेषान्तरनिषेधः क्रियते तेनैव सह निर्विशेषत्वरूपविशेषस्यापि निषेधो विषयः इति वाच्यम्। अत्र ग्रन्थकाराः दृष्टान्तं ददति, गुहायां न शब्दः इति यः शब्दः प्रयुज्यते सः गुहायां स्वात्मानमपि निषेधति, शब्दान्तरमपि निषेधति। यतः प्रतियोगितावच्छेदकं शब्दत्वम् उभयसाधारणं वर्तते। एवमेव निर्विशेषत्वम् इत्यत्र विशेषसामान्याभावो यदा वक्तव्यः बहिः स्थित्वा उच्यमानशब्दे, एवञ्च विशेषत्वरूपप्रतियोगितावच्छेदकधर्मः निर्विशेषाभावरूपविशेषसाधारणः इति कृत्वा तमपि निषेधति। एवञ्च निर्विशेषत्वं धर्मः इति स्वीकृत्य, नाम अभावरूपः धर्मः इति स्वीकृत्य सः वारणीयः इति कृत्वा निर्विशेषत्वस्य तत्त्वावेदकप्रमाणबोध्यत्वं नास्ति इति एकमेव वाक्यं। परन्तु निर्विशेषं ब्रह्म इति वाक्यं यदस्ति तदपि शुद्धं ब्रह्मावेदकमेव इदानीं स्यात्। केवलो निर्गुणः इत्यादि श्रुतेः, भवद्भिः निर्विशेषं ब्रह्म इति वाक्यं स्वीकृतं मया पूर्यते आर्याः। केवलो निर्गुणः इत्यादि श्रुतेः अवान्तरतात्पर्येण निर्विशेषत्वादिबोधकत्वं न तु मुख्यतात्पर्येण। एवञ्च अस्मिन्नेव वाक्ये मुख्यतात्पर्येण किञ्चित् बोधकत्वम्, अवान्तरतात्पर्येण किञ्चित् बोधकत्वं। तत्र वाक्यं विभज्य इति न स्वीकर्तव्यम्। एवञ्च केवलो निर्गुणः इति एतस्मिन् वाक्ये मुख्यतात्पर्यविषयत्वं भवति ब्रह्मणि, अवान्तरतात्पर्यविषयत्वं भवति निर्विशेषत्वम्। यदि विषयत्वम् इत्येव उच्येत तर्हि एतद्वाक्यं तत्त्ववेदकमेव इदं वाक्यं, पुनः तत्र परिचायकमेव इति स्वीकृतं मया। कपिलां गाम् आनीय तास्नादिमतीयं गौः इति वत् अस्तु, परन्तु
तत्र तादृश अर्थात तत्त्वावेदक प्रमाण विषयत्वमात्रोक्तौ अतिव्याप्तिर्भवति, अधिकांशनिवेशे इष्टापत्तिर्भवति इति तद्विषये एतावत्पर्यन्तम् उत्तरं न दत्तम्। अत्र मया इदानीं गम्यते, अपराह्णे पुनरागम्यते। इदमेव उत्तरम् अत्र निर्विशेषत्वस्य यदि